ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यन्तमकिं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अदविंशः सर्गः। सतां पतिव्रतां दीनान् निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः। सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः। मां दृष्ट्वा नागनासोरुगूहमानस्तनोदरम् आदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि। कामये त्वा विशालाक्षि बहुमन्यस्व मां प्रिये। सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः। व्यपसर्पतु ते सीताभयं मत्तः समुत्थितं स्वधर्मो रक्षसां भीरु सर्वदैव न संशयः। गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैततु कामां तु न त्वां प्रक्ष्यामि मैथिली। कामं कामशरीरे मे यदा कामं प्रवर्तताम् देवि नेह वयं कार्यं मयि विश्वसिय प्रिये। प्रणयस्सवतत्वेन मैवं भूः शोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम्। अस्तानेऽप्युपवासश्च नैतान्यौपैकानि ते विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्षाणि च पानानि शयान्यासनानि च शयनान्यासनानि च गीतं नृत्यं च वाद्यं च लभवां प्राप्य मैथिलीं। स्त्रीरत्नमसि मैवं भो कुरु गात्रेषु भूषणं मां प्राप्य हि कथन्नु स्यात् त्वमनर्हासु विग्रहे। इदं ते चारु सञ्जातं यौवनं यतिवर्तते यदतीतं पुनर्नैति स्रोतस्येग्रमपामि वा। त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमा त्वन्या तवास्ति सुभदर्शने। त्वां समासाद्य वैदेहि रूपयौवनशालिनीं कः पुमानतिवर्तेत साक्षादपि पितामहः। यद्यत्पश्यामि ते गात्रं सीतां सुसदृशानने तस्मिन् पृदुस्रोनिचक्षुर्मम निबध्यते। त्वां समासाद्य वैदेहि रूपयौवनशालिनीं कः पुमानतिवर्तेत साक्षादपि पितामहः। यद्यत्पश्यामि ते गात्रं सीतां सुसदृशानने तस्मिन् पृदुस्रोनिचक्षुर्मम निबध्यते। भव मैथिली भार्या मे मोहमेनं विसर्जय
बह्वीनामुत्तमस्त्रीणामहृतानामिततस्ततः सर्वासामेव भद्रन्ते ममाग्रमहिषी भवा लोकेभ्यो यानि रत्नानि सम्प्रमत्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनीं नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहाद्वीर्यमप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विवृधितध्वजा असक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छया क्रियतामद्य प्रतिकर्म तवोत्तमम् सप्रभान्यवसज्यन्तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुक्ष्व भोगान् यदा कामं पिबभिरुरमस्व च यदेष्टं च प्रयच्छ त्वं पृथिवीं वा धनानि च रमस्व मयि विस्रब्धा दृष्टमज्ञापमस्व च मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव बुद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चीरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः प्रतिस्तण्डिलशायी सशङ्के जीवति वानव न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरो बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि महस्ता त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुस्कीर्तिमिन्द्रहस्तगतामिव चारुस्मिते चारुदति चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुपर्णपन्नगं यदा क्लिष्टकौसेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिर्नोपलभाम्यहम् अन्तःपुरनिवासिन्यस्त्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वसां मैश्वर्यं कुरु जानकी महस्यसितसाङ्कान्ते महस्यसितकेशान्ते त्रैलोक्यप्रवरास्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यदा यानि वै श्रवणे शुभ्रुरत्नानि च धनानि च तानि लोकां सशुश्रोणि मां च भुक्ष्व यदा सुखं न रामस्तपसा देवि न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसा पिब विहरमरमस्व भुक्ष्य भोगान् धननियचं पिब विहरमस्व भुक्ष्व भोगान् धननिचयं प्रदिशामि वेदिनी च मयि लललने यदा सुखत्वं त्वयि च समेक्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहारमया सह वीरुकाननानि कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहारमया सह वीरुकाननानि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 20 सर्गः समाप्तः। आपदमपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्तमास्ताय दुःखक्षयकरो भव।
अद एकविंशः सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं सुसिद्धिमिव पापकृत् अकार्यन्न मया कार्यमेकपस्न्या विगर्हितम्। कुलं सम्प्राप्तया पुण्यं कुले महति जातया एक एव मुक्त्वा तु वैदेही रावणन्तं यशस्विनीं राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीतु। नाहमौपयिकी भार्या परभार्या सती तव साधु धर्ममवेक्षस्व साधु साधु व्रतञ्चर। यदा तव तदान्येषां दाररक्ष्या निशाचर आत्मानमुपमां कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियम्। नयन्ति निकृतिप्रज्ञं परदारा पराभवम् इह सन्तो न वा सन्ति सतो वा नानुवर्तसे तदा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पत्यमुक्तं विचक्षणैः राक्षसानामभावाय त्वन्वा न प्रतिपद्यसे। अकृतात्मनमासाद्य राजानमनये रतं समृद्धानि विनिष्यन्ति राष्ट्राणि नगराणि च। तदेयं त्वां समासाद्य लङ्कारत्नौघसङ्कुला अपराधात्तवैकस्य न चिराद् विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। दिष्ट्यैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः शक्या लोभयितुं नाहमैश्वर्येण धनेन वा अनन्या राघवेनाहं भास्करेण भास्करेण प्रभायधा उपदाय भुजं तस्य लोकनाथस्य सत्कृतं। कथं नामोपदास्यामि भुजमन्यस्य कस्यचित् अहमौपयिकी भार्या तस्यैव वसुधापतेः। प्रतस्नातस्य धीरस्य विद्येव विदितात्मनः साधु रावणरामेण मां समानय दुःखिताम्। वने वासितया सार्धं करण्येव गजाधिपं मित्रमौपयिकं कर्तुं रामस्थानं परीप्सत। वदञ्चानिच्छता घोरं त्वयासौ पुरुषर्षभः विदितः स हि धर्मज्ञशरणागतवत्सलः। तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्वत्वं चैनं शरणागतवत्सलं। माञ्चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि। एवं हि ते भवे स्वस्ति सम्प्रदाय रघुत्तमे। अन्यदा त्वं हि कुर्वाणो वधं प्राप्स्यसि रावणः। वर्जयेद्वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरं त्वद्विदन्तु न कुसंक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषशब्दं श्रोष्यसि त्वं महास्वनं शतक्रतुविसृष्टस्य निर्घोषमशनेरिव। यः शीघ्रं सुपर्वाणो ज्वलितास्यायिवोरगाः यशवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः।
रक्षांसि परिनिघ्नन्तः पुर्यामस्यां समन्ततः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् सरामगरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान् अपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभिर्विक्रमैः जनस्थाने हतस्थाने निहते रक्षसां बले असक्तेन त्वया रक्ष कृतमे तदसाधु वै आश्रमन्तु तयो शून्यं प्रविश्य नरसिंहयोः गोचरं गतयोर्भ्रात्रोरपनीता त्वया धमा न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं सुनाशार्धूलयोरिव तस्य ते विग्रहेताभ्यां युगग्रहणमस्थिरम् वृत्रस्येवेन्द्रबाहुभ्यां बाहुरेकस्य निग्रहः क्षिप्रं तपसनादो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्य प्राणानादास्यते शरैः गिरिङ्कुबेरस्य गतोदवालयं सभां गतो वा वरुणस्य राज्ञः गिरिङ्कुबेरस्य गतोदलालयं सभां गतो वा वरुणस्य राज्ञः असंशयं दासरथेर्न मोक्षसे महाद्रुमकालहतोऽसनेरिव गिरिङ्कुबेरस्य गतोदवालयं सभां गतो वा वरुणस्य राज्ञः असंशयं दासरथेर्न मोक्षसे महाद्रुमकालहतोऽसनेरिव इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकविंशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अदद्वाविंशः सर्गः सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यदा यदा सान्त्वयिता वश्य स्त्रीणां तदा यदा प्रियं वक्ता परिभूतस्तदा तदा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः ध्रुवतो मार्गमासाद्य हयानिवसु सारथिः वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् त्वनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान्न त्वां घातयामि वरानने वदार्हामनमानार्हा मिथ्या प्रव्रजिते रतां परुषानीह वाक्यानि यानि ब्रवीषि मां तेषु वदो युक्तस्तव मैथिलिदारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरब्धसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितौ यो मे यो वदिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनीम् ऊर्ध्वं द्वाभ्यां तु मासाभ्यां भर्तारं मामनिच्छतीं मम त्वां प्रातरासार्धमालभन्ते महानसे तां त्यज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानिकीं देवगन्धर्वकन्यास्ता विषेदुर्विकृते क्षणाः ओष्टप्रकारैरपरा वक्त्रैर्नेत्रैस्तदा पराः सीतामास्वायं यामासुस्तर्जितां तेन रक्षसा ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तसौण्डीर्यगर्वितं
नूनन्न ते जनः कश्चिदश्चि निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणोऽस्माद्विगर्हितात् मां हि धर्मात्मनः पत्नीं शुचिमिव शशीपतेः त्वदन्यस्त्रियुलोकेषु प्रार्थयेन्मनसापि कः राक्षसादमरामस्य भार्याममिततेजसः उक्तवानसि यच्चापं क्व गतस्तस्य मोक्षसे यदा दृप्तश्च मातङ्गस्य सश्च सहितो वने तदा द्विरदवद्रामस्त्वं शशवत्स्मृतः सत्त्वमिक्ष्वाकुणादं वै क्षिपन्निह न लज्जसे चक्षुषोर्विषयं तस्य न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मान्मामनार्यनिरीक्षतः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मान्ते न जिह्वा व्यवसीर्यते असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वां कुर्मि दशग्रीव भस्मार्हतेजसा नापहर्तुमहं शक्या तस्या रामस्य धीमतः विधिस्तव वदाद्धाय विहितो नात्र संशयः सूरेण दनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्दिदारचौर्यं त्वया कृतं सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्कासो महाभुजशिरोधरः सिंहसत्त्वगतिश्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्देन भुजगेनेव मन्दरः दाभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः सुशुभे शलसङ्कासशृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नमर्दहीनमनुव्रते नाशयाम्यहमद्य त्वां सूर्यः सन्ध्यामिव ऊजसा युत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिदेश ततः सर्वा राक्षसी घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणान्तधा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम् अस्तिपाद्यस्वपाद्यौ च गोपदीं पादचूलिकाम् एकाक्षीमेकपादीं च पृदुपादीमपादिकाम् अतिमात्रशिरोग्रीवामतिमात्रकुचोधरीम् अतिमात्रास्य नेत्रां च दीर्घजिह्वामजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं सुकरीमुखीं यदा मद्वशसा सीता क्षिप्रं भवति जानकी तदा कुरुत राक्षस्य सर्वाः क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिवेदनैः आवर्जयत वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्र पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयतु उपगम्य ततः क्षिप्रं राक्षसी धान्यमालिनीं
परिष्वज्य दशग्रीवमिदं वचनमब्रवीतु मया क्रीडमहाराज सीतया किन्तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वरा नूनमस्या महाराजन दिव्यान् भोगसत्तमान् विदधात्यमरश्रेष्ठस्तव बाहुबलार्जितान् अकामां कामयानस्य शरीरमुपतत्यते इच्छन्तीं कामयानस्य प्रैतिर्भवति शोभना एवमुक्तस्तु राक्षस्या सुमक्षिप्तस्ततो बलीं प्रहसन्मेघसङ्कासो राक्षसस्सन्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेश निवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमं समैथिलीं धर्मपरामवस्थितां प्रवेपमानां बलिवत्स रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्मप्रविवेश भास्वरम् समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिवस्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्मप्रविवेश भास्वरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 12 सर्गः समाप्तः। आपदामहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अथ 23 सर्गः। इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निजगामः। इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निजगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ता सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं पुरुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत्। आमन्त्र्य क्रोधतां राक्षीं सीतां करतलोदरीं। प्रजापतीनां षण्णान्तु चतुर्दो ह्यः प्रजापतिः मानसो ब्रह्मणपुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसस्तुतः मानसस्तुतः। नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षि रावणस्य रावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गि वाक्यं किन्नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयने कोपान् मार्जारसदृशे क्षणां येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रगसा नाम राक्षसी क्रोधमूर्छिता भत्सयन्ती तदा घोरमिदं वचनमब्रवीत्। वीर्योऽसिक्तस्य सूर्यस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किन्न लप्स्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागान् त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितं
अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीतु। असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमुद्रस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसे मे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीतु। यस्य सूर्यो न तपति भीतो यस्य च मारुतः नवाति चाचितापाङ्गे कित्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै भयात्। शैलाश्च शुभ्रोपानीयं जलदाश्च यदेच्छति। तस्य नैऋतराजस्य राजराजस्य भामिनीं। किन्त्वन्न कुरुषे बुद्धिं भार्यार्दे रावणस्य हि। साधु ते तत्त्वतो देवि कदितुं साधु भामिनीं। गृहाण सुस्मिते वाक्यमन्यदा न भविष्यसि। किन्त्वन्न कुरुषे बुद्धिं भार्यार्दे रावणस्य हि। साधु ते तत्त्वतो देवि कदितुं साधु भामिनीं। गृहाण सुस्मिते वाक्यमन्यदा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 23 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। अद 24 सर्गः। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषा नार्यवोचुस्तां वाक्यमप्रियम्। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषा नार्यवोचुस्तां वाक्यमप्रियम्। किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हशयनोपेते नवासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्यहरमनोरामन् रत्नत्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गम्य विहारस्व यदा सुखम्। मानुषी मानुषं तन्तु राममिच्छसि शोभने। राज्याद्भ्रष्टमसिद्धार्थं विक्लवं त्वमनिन्दिते। राक्षसीनां वच श्रुत्वा सीता पद्मनिवेक्षणा नेत्राभ्यामश्रुपूर्णाभ्यामिदं वचनमब्रवीत्। यदिदं लोकविद्विष्टमुदाहरदसङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं कादत मां सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः। तन्नित्यमनुरक्तास्मि यदा सूर्यं सुवत्सला। यदा शची महाभागा शक्रं समुपतिष्ठति। अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा। लोपमुद्रा यदा गस्त्यं सुकन्याच्यवनं यदा। सावित्री सत्यवन्तं च कपिलं श्रीमती यथा। सौदासं यदयन्तीव केशिनी सगरं यदा। नैषदं दमयन्तीव भैमीपतिमनुव्रता। तदाहमिक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भर्सयन्ति स्वपुरुषैर्वाक्यैरावनचोदिताः। अवलीनः स निर्वाक्यो हनुमान् शिंसुपाद्रुमे। सीतां सन्तर्जयन्तीस्ता राक्षसीरशृणोत्कपिः। तामभिक्रम्य संक्रुद्धा वेपमानां समन्ततः।
वृषं संलिलिहुर्दीप्तां वृषं सल्लिलुहुर्दीप्तान् प्रलम्बान् दशनच्छदान् ऊचुश्च परमक्रुद्धाः प्रगृह्यासु परस्वदान् नेयमर्हति भर्तारं रावणं राक्षसाधिपं संवस्यमाना भीमाभिराक्षसीभिर्वराननां साबाष्पमुपमार्जन्तीं शिंसुपां तामुपागमत् ततस्तां शिंसुपां सीता राक्षसेभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरधारिणीं वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शनाम् अब्रवीत् कुपिताकारा कराला निर्नतोदरीं सीते पर्याप्तमेतावद्वस्तु स्नेहनिदर्शितः सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममापि तु वच पद्यं ब्रुवन्त्या कुरु मैथिलीं रावणं भज भर्तारं सर्वरक्षसाम् विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेहि दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानामीश्वरी भवाम् अग्ने स्वाहा यदा देवी शचीवेन्द्रस्य शोभने किन्ते रावण वैदेहि कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्यातु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीता मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुधर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिलीं न च न कुरुषे वाक्यं हितं कालपुरःसरम् आनीतासि समुद्रस्य पार्यमन्यै दुरासदं रावणान्तःपुरं घोरं प्रविष्टाश्चासि मैथिलीं रावणस्य गृहे रुद्धामस्माभिस्तु सुरक्षितां न त्वां शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हि तदादिन्या वचनं मम मैथिलीम् अलमश्रुप्रपातेन त्यज शोकमनर्दकं भज प्रीतिं प्रहर्षं च त्यजयिता नित्यदैन्यतां भज प्रीतिं प्रहर्षं च त्यजयिता नित्यदैन्यतां सीते राक्षसराजेन सह क्रीडयदा सुखम् जानासि हि यदा वीरस्त्रीणां यौवनमध्रुवं यावन्न ते व्यतिक्रामे तवा सुखमवाप्नुहि उद्यानानि च रम्यानि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे स्त्रीसहस्राणि ते सप्तवशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वाते हृदयं भक्षयिष्यामि मैथिलीं यदि मे व्याहृतं वाक्यं न यदावत्करिष्यति ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्चूलमिदं वचनमब्रवीतु इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां रावणेन हृतां दृष्ट्वा दौर्हृदो मे महानभूत् यत्कृत्प्लीहमत्मतोत्पीडं हृदयं च सबन्धनम्
अन्त्राण्यपि तदा शीर्षं खादेयमिति मे मतिः। ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीतुं कण्ठमस्यानुशंसाया पीडयामकिमास्यते। निवेद्यतां ततो राज्ञे मानुषीसावृतेतिह नात्र कश्चन सन्देहः कादतेति स वक्ष्यति। ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीतुं विशस्येमां ततः सर्वा समां कुरुतपीलुकां विभजाम ततः सर्वा विवादो मे न रोचते। पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु ततः सोऽर्पणका नाम राक्षसी वाक्यमब्रवीतु अजामुख्या यदुक्तं हि तदेव मम रोचते। सुराचानीयतां क्षिप्रं सर्वलोकविनाशिनी मानुषं मां समास्वाद्य नृत्यामोदनिकुम्भिलाम्। एवं संवर्ष्यमाना सा सीतासुरसुतोपमा राक्षसेभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति। एवं संवर्ष्यमाना सा सीतासुरसुतोपमा राक्षसेभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अद पञ्चविंशः सर्गः। तदा तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम सौम्यानां रुरोधजनकात्मजा। तदा तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम सौम्यानां रुरोधजनकात्मजा। एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनीम् उवाच परमस्त्रस्ता बाष्पगद्गदया गिरां न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं काददमां सर्वा न करिष्यामि वो वचः। सा राक्षसी मध्य गता सीतासुरसुतोपमा न शर्मलेवे दुःखार्ता रावणेन च तर्जिता। वेपते स्मादिकं सीता विशन्ति वाङ्गवात्मनः वने यूदपरिभ्रष्टा मृगी कोकैरिवार्धिता। सात्वशोकस्य विपुलां शाकामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा। सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति। सा वेपमाना पतिता प्रभाते कदली यथा राक्षसीनां भयत्रस्ता विषन्नवदना भवतु। तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा तदृशे कम्पिनी वेणी व्यालीव परिसर्पति। सा निःश्वसन्ती दुःखार्ता शोकोप अतचेतना अत्ताव्यसृजदश्रूनि मैथिली विललापः। आरामे चिदुःखार्ताः पुनर्लक्ष्मणेति च आश्वश्रु मम कौसल्ये आसुमित्रेति वामिनी। लोकप्रवादः सत्योऽयं पण्डितैः समदाहृता। लोकप्रवादः सत्योऽहं पण्डितैः समुदाहृतः। अकाले दुर्बलो मृत्युस्त्रिया वां पुरुषस्य वां यत्राहमेवं क्रूराभिराक्षसीभिरिहार्दिता। जीवामि हीना रामेण मुहूर्तमपि दुःखिता। येऽप्साल्पपुण्यकृपणा विनशिष्याम्यनाधवतु समुद्रमध्येनौ पूर्णा वायुवेगैरिवाहता। भर्तारं तमपश्यन्ति राक्षसी वशमागता।
सीदामि खलु शोकेन कूलन्तो यहतं यदा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनीं धन्या पश्यन्ति मे नादं कृतज्ञं प्रियवादिनं सर्वथा तेन हीनाय रामेण विदितात्मना तीक्ष्णं विषमिवास्वाद्य दुर्लभं मम जीवितं कीदृशन्तु मया पापं पुरा जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं सुदारुणं जीवितं त्यक्तुमिच्छामि शोकेन महता वृता राक्षसीभिश्च रक्ष्यन्त्या रामो नासाध्यते मया दिगस्तु खलु मानुष्यं दिगस्तु परवस्यतां न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितं दिगस्तु खलु मानुष्यं दिगस्तु परवस्यतां न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चविंशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः।